देवर्षये नमः। ॐ रसात्मकाय नमः। ॐ सर्वदुःखाधिकाय नमः। ॐ विद्याराशये नमः। ॐ परमगोचराय नमः। ॐ शोषाय नमः। ॐ विशेषाय नमः। ॐ विगतकल्मषाय नमः। ॐ रघुनायकाय नमः। ॐ वर्णश्रेष्ठाय नमः। ॐ देवासुरनमस्कृताय नमः। ॐ देवा सर्वदेवमयाय नमः। ॐ चक्रणे नमः। ॐ शारङ्गपाणये नमः। ॐ रघुत्तमाय नमः। ॐ मनुषे नमः। ॐ बुद्धाय नमः। ॐ अहङ्काराय नमः। ॐ प्रकृतये नमः। ॐ अव्ययाय नमः। ॐ अहिल्यातानाय नमः। ॐ स्वामिने नमः। ॐ पितृभक्ताय नमः। ॐ वरप्रदाय नमः। ॐ न्यायाय नमः। ॐ न्यायिने नमः। ॐ नयने नमः। ॐ श्रीमते नमः। ॐ नयाय नमः। ॐ नग्धराय नमः। ॐ ध्रुवाय नमः। ॐ लक्ष्मीसुन्दरवरदरे नमः। ॐ देवेन्द्राय नमः। ॐ बलिमर्दनाय नमः। ॐ बाणाय मर्दनाय नमः। ॐ यज्ञे नमः। ॐ अनुत्तमाय नमः। ॐ मणिसेविताय नमः। ॐ देवाधिराय नमः। ॐ शिवधनपराय नमः।